गणनायकाय गणदैवताय गणाध्यक्षाय धीमहि गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि गुणातीताय गुणाधीशाय गुणप्रविष्टाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि शिवं प्रजागे शिवमस्तु मह्यम् या दिव्या आपः पयसा सम्बभूवुः या अन्तरिक्षभूतपार्थिवीर्याः या सामषाढा अनुयन्ति कामम् तान आपः शग्स्यो न भवन्तु याश्च कोऽप्यायाश्च नाद्याः समुद्रियाः याश्च वैशन्ति ऋतप्रासचीर्याः या सामषाढा मधुभक्षयन्ति तान आपः शग्स्यो न भवन्तु तन्नो शं न इन्द्राग्ने भवतामवोभिः शं न इन्द्रावरुणा रातहव्या शमिन्द्रा सोमा सुविताय शम्योः शं न इन्द्रा पूषणा वाजसातो शं नो भगः शमुनः शंसो अस्तु शं न पुरन्दे शमु सन्तु रायः शं न सत्यस्य सुयमस्य शंस शं नो अर्यवा पुरुजातो अस्तु शं नो दाता शमुधर्ता नो अस्तु शं न उरुचि भवतु स्वदाभिः शं रोदसी बृहति शं नो अद्रि शं नो देवानां सुहवानि सन्तु शं नो अग्निर्ज्योतिरनीको वस्तु शं नो मित्रावरुणावश्विनाशम् शं न सुकृतां सुकृतानि सन्तु शं न इशिरो अभिवादो वादः शं नो द्यावाः पृथिवी पूर्वहूतौ शं अन्तरिक्षं दृशये नो अस्तु शं न ओषधिर्वनिनो भवन्तु शं नो रजसस्पतिरस्तु जिष्णुः शं न इन्द्रो वसुभिर्देवो अस्तु शं आदित्यैर्वरुणस्तु शंसः शं नो रुद्रो रुद्रेभिर्जलाशः शं न स्पष्टाग्नाभिरिह शृणोतु शं न सोमो भवतु ब्रह्म शं नो ग्रावाणशमु सन्तु यज्ञाः शं न स्वरूणामितयो भवन्तु शं न प्रस्पर्शं वस्तु वेदिः शं न सूर्य उरुचक्षा उदेतु शं न चतस्रः प्रदिशो भवन्तु शं न पर्वता ध्रुवयो भवन्तु शं न सिन्धवः शमु सन्त्वापः सर्वेषां